नैकं शास्त्रम् अधीयानो गच्छति शास्त्रनिर्णयम् इति उक्तिः वस्तुतः चरितार्थः जाता। भवद्भिः विविधानि शास्त्राणि पठितानि, विविधगुरुभ्यः अध्ययनं कृतं। पुनः यदा स्वयं भवन्तः शिक्षकरूपेण सागरविश्वविद्यालये अथवा अन्य संस्थासु पाठितवन्तः, इदानीं यथा भवतां गुरुपरम्परा अतीव समृद्धा अस्ति तथैव शिष्यपरम्परा अपि अतीव समृद्धा अस्ति। इदानीं भवतां शिष्येषु इदानीं केषाञ्चन नामानि अथवा तेषां कार्यविषये किञ्चित् वदन्ति तर्हि अस्माकं कृते प्रेरणास्पदं भवेत्। केषाञ्चन नैव बहूनि नामानि सन्ति। यत् एतत् महत् गौरवम् अहं बिभर्मि यद् मम बहवः शिष्याः सन्ति ये यथा पात्रविशेषे न्यस्तं व्रजति गुणान्तरं शिल्पमाधातु इति यत् कालिदासेनोक्तं, पात्रविशेषे मम यत् स्वल्पं ज्ञानमासीत् तत्र तेषु प्रतिफलितं विशिष्टं च सञ्जातम्। एतादृशाः शिष्याः मया नैके प्राप्ताः इति महत् गौरवम् अहं बिभर्मि। यद् सागरे उत्कलप्रान्तात् बहवः छात्राः, मेधाविनः छात्राः, तदानीं यदा अहं तत्र आचार्याध्यक्षः आसं ते आगच्छन्ति स्म। तेषु इदानीम् अत्यन्तमेव प्रतिष्ठितेषु विश्वविद्यालयेषु आचार्यपदम् अलङ्कुर्वन्ति केचन। मम एम.ए. कक्षासु ये छात्राः आसन् तेषु रामरतनपाण्डेय कश्चन आसीत्। स बेङ्के धनागारे अधिकारी बभूव, किन्तु संस्कृतं प्रति अनुरागः आजीवनं तेन रक्षितः। तेन सागरविश्वविद्यालये शोधयात्राम् अधिकृत्य ग्रन्थः प्रणीतः, संस्कृतसाहित्ये चाणक्यकथा इति विषयम् अधिकृत्य मम निर्देशने तेन शोधकार्यं कृतं। तस्य शोधग्रन्थः प्रकाशितः। अनुपलब्ध अप्राप्त संस्कृतनाटक इति विषयमादाय तेन डिलिट् कार्यं कृतं मम निर्देशने, तदपि कार्यं पुस्तकाकारं प्रकाशितम् इति। वरिष्ठछात्रेषु अयं रामरतनपाण्डेयः वर्तते। अनन्तरं च आचार्य कुसुमपुर्या मम एम.ए. कक्षासु मम छात्री वा आसीत्। सा सागरविश्वविद्यालये आचार्यपदात् सेवानिवृत्ता। आशा सर्वटे वर्या विदुषी वर्तते। एम.ए. कक्षासु मम विद्यार्थिनी सा आसीत्। सापि सागरविश्वविद्यालये प्रवाचकपदम् अलङ्कुर्वाणा सेवानिवृत्ता बभूव। अनन्तरं च क्षेत्रवासी पण्ड्या महोदयः वर्तते, पर्तुल्ला विश्वविद्यालये आचार्यपदात् सेवानिवृत्तः वर्तते। सोऽपि मम निर्देशने शोधकार्यम् अपूरयत्। एम.ए. कक्षासु मम छात्रः आसीत्। रामलखनपाण्डेयः मम वरिष्ठछात्रेषु अयं रामलखनपाण्डेयः वर्तते। इदानीं साहित्यशास्त्रे अत्यन्तमेव निष्णातेषु विद्वत्सु परिगणनार्हः वर्तते। सुकविर्वर्तते। अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालये एव साहित्यविभागे आचार्यः असौ अभवत्। आचार्यपदाच्च सेवानिवृत्तः वरिष्ठः विद्वान् वर्तते। एवमेव अनामिका, एवमेव कनिष्ठिका यां गणनार्हः वर्तते। इदं प्रथमतया अत्यन्तमेव मम प्रियः पण्डितः वर्तते अयं रमाकान्तपाण्डेयः। मया साक्षात् नैव अध्यापितः, किन्तु शोधकार्यं मन्निर्देशने अनेन विहितं। सागरम् आगत्य अत्यन्तमेव मेधावी वर्तते, सुयोग्यः वर्तते। एतदपि अहं कथयामि यद् मया यथा अध्यापनं प्राचीनकाले गुरुकुलेषु कुर्वन्ति स्म तथा नैष्ठिकतया अध्यापनं मया नैव कृतं। बहूनि कार्याणि भवन्ति स्म। अहम् अधिष्ठात्रिपदे अहं नियुक्तः, अहं वरिष्ठः आचार्यः अस्मि, नाना कार्येषु व्यापृतो भवामि, कक्षासु पाठयामि, किन्तु यथा अत्यन्तमेव साभिनिवेशं प्राचीनकाले गुरवः अध्यापयन्ति स्म तथा अध्यापनं कर्तुम् अहं नैव शक्नुवम् इति इदानीमपि किञ्चित् ग्लानिमहम् अनुभवामि। यतोहि वेतनं तु अस्माभिः प्राप्यते अध्यापनाय, किन्तु विश्वविद्यालयः नानाकार्येषु नियोजयति अध्यापकान्। तत्र डीन् पदे यदा नियुज्यते जनः तद् दीनदशा तत्र भवति। 1000 पञ्जिकाः समक्षं वर्तन्ते, ताः सर्वाः निर्वर्तनीयाः भवन्ति। नाना उपवेशनेषु
उपवेष्टव्यं भवति। नाना अवान्तरकार्येषु विश्वविद्यालयः नियोजयति। अहम् आचार्याध्यक्षः भवामि अत एव, किन्तु तथापि अध्यापनम् अवश्यमेव करणीयं। केचन अध्यक्षाः अस्माकं विश्वविद्यालये तादृशाः आसन् यैः अध्यापनं परित्यक्तम्। इदानीं वयम् अध्यक्षाः सञ्जाताः, अत एव अध्यापनं किमर्थं कुर्मः? अन्ये ये प्रवृत्तिपदे नियुक्ताः सन्ति अस्माकं विभागे, ते अस्माकं कक्षा गृह्णन्तु इति ते कुर्वन्ति स्म। मया एतत् न कृतं कदापि। साभिनिवेशं सायासम् अध्यापनं तु यावत् करणीयं तावत् करोमि स्म, किन्तु यावता परिश्रमेण, यावता अध्यवसायेन, यावता अभिनिवेशेन अध्यापनं करणीयमासीत्, तावता अभिनिवेशेन अहम् अध्यापनं कर्तुं नैव शक्नुवम् इति अत्यन्तमेव खेदकरी स्थितिर्वर्तते। एतदहं कथयामि, यतोहि विश्वविद्यालयेषु इयं खेदकरी स्थितिर्वर्तते। ये अध्यापकाः भवन्ति ते अवान्तरकार्येषु तथा नियुज्यन्ते यत् तेषाम् अध्यापनप्रवृत्तिः क्षीयते। नानाविध अवान्तरकार्येषु ते आत्मानं साभिनिवेशं नियोजयन्ति, तो अध्यापनं विस्मरन्ति इत्यपि क्वचित् भवति। इदानीम् एषा समस्या सर्वेषु इदानीम् अधिकतरं वर्तते, अत एव अहं कथयामि। किन्तु मया तु कक्षा नैव परिहृताः। कक्षा अवश्यमेव ग्रहीतव्या, यावत् शक्यम् अध्यापयामि, यावत् जानामि तावत् अध्यापयामि। किन्तु मम छात्राः तादृशाः उदाराः, यत्किमपि मया अध्यापितं तैः बहु कृतं। तो यद्यत् प्रयोगविषये मया भाविकम् उपदिश्यते तस्यै तत्तद्विशेषकरणात् प्रत्युपदिशति मां बालाः इति गुरुः कथयति मालविकाग्निमित्रे। एतादृशी मम शिष्या वर्तते, यत् किमपि अहम् अध्यापयामि तस्य विशेषकरणं करोति, तद् विशिष्टं सम्पादयति, तद् बहुकृत्य मां प्रत्युपदिशति। एतादृशाः क्वचित् छात्राः अपि मया लब्धाः, एतादृशाः मेधाविनः। नाम यदि गृह्णामि तर्हि अयं रमाकान्तपाण्डेयः वर्तते। दिङ्मातर्निर्देशनं मया कृतं शोधनिर्देशनकाले। अनेन बहु तत्र ज्ञानार्जनं कृतम्। आत्मा अनेन निर्मितः, चरित्रं शिक्षा जीवनम् अनेन स्वयं निर्मितं स्वाध्यायेन। एवमेव भागीरथीर्नन्दः वर्तते। लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये अत्यन्तमेव वरिष्ठः साहित्याचार्यः वर्तते। सोपि एमे कक्षासु अनन्तरं च शोधकार्येषु मम छात्रः अभवत्। पूर्णचन्द्र उपाध्यायः वर्तते, राजस्थाने अत्यन्तमेव वरिष्ठः आचार्यः वर्तते। नारायणदासः वर्तते, अत्यन्तमेव मेधावी वर्तते। संस्कृते बहु लेखनं तेन कृतं, पत्रिका सम्पादिता। आचार्यस्य एतदेव गौरवं भवति यत् छात्राः आयान्ति, छात्राः अध्ययनं कुर्वन्ति। एतत् कस्यापि गुरोः कृते गौरवास्पदं भवति। तो मया छात्राः लब्धाः, ते मया अध्यापिताः, तेन ममापि उपकारः सञ्जातः। यतोहि यावत् अध्यापनं क्रियते तत् छात्रस्य कृते उपकारकं भवति वा न वा, किन्तु गुरोः कृते अवश्यमेव उपकारकं भवति। यतोहि यावत् अध्यापनं विधीयते तावत् स्वकीयमेव ज्ञानम् उज्ज्वलतरं भवति। अयमेव मम अनुभवः। अनयैव धिया मया अध्यापनं कृतं। ये छात्राः आसन् तैः गृहीतं, किञ्चित् यथाशक्यं गृहीतं, तैः स्वकीयं जीवनं स्वयमेव निर्मितं। तेषां इदानीं या जीवनदिक् वर्तते तया अहं परितुष्यामि इत्येव वक्तुम् ईहे। तो एतद् भवति यद् यदा छात्राणां स्मरणं क्रियते संस्कृतपण्डितैः, तदा क्वचित् कन्यकाः विस्म्रियन्ते। मया याः महिलाः आसन् कक्षासु, कन्यकाः वा आसन्, तासु काश्चन महिलाः अत्यन्तमेव निपुणाः, अत्यन्तमेव मेधाविन्यः, विदुष्यः सञ्जाताः। मया कुसुमभूर्यावर्यायाः नाम गृहीतम्। एवमेव वन्दना त्रिपाठीवर्या, इयम् आचार्यवर्याणां बच्चुलालावस्थिवर्याणां पुत्री वर्तते। दर्शने अस्य अध्ययनं वर्तते, विशिष्टता वर्तते। इयम् उज्जयिन्यां स्नातकोत्तरमहाविद्यालये आचार्यपदम् अलङ्करोति। एवमपि मम एमे कक्षासु विद्यार्थिनी आसीत्। कृष्णा जैन् इति अपरा वर्तते, सापि विदुषी वर्तते। ग्वालियर् नगरे महाविद्यालये सेवां करोति स्म। एवमेव शर्मिला चटर्जी, परस्तात् विवाहानन्तरं शर्मिला बागची इति तस्याः व्यपदेशः सञ्जातः। सा बडोदरा विश्वविद्यालये ओरियेण्टल् संस्थानमध्ये, प्राच्यविद्याशोधसंस्थानमध्ये शोधाधिकारिपदम् अलङ्करोति स्म। इदानीं सापि सेवानिवृत्ता सञ्जाता। एतादृशं मम दीर्घं जीवनं वर्तते। एतदपि मत्कृते गौरवास्पदं वर्तते। यदा अहं सेवानिवृत्तः, मम ये बहवः छात्राः आसन् तेपि सेवानिवृत्ताः वर्तन्ते। ओमप्रकाश राजपाली वर्तते, रामलखन पाण्डेयो वर्तते, इयं शर्मिला चटर्जी वर्तते। बहवः
छात्राः बह्व्यश्च विदुश्च ये या मम विद्यार्थिन्यः आसन् ताः सेवानिवृत्ताः सञ्जाताः, किन्तु सर्वाः योग्याः सन्ति, सर्वे योग्याः सन्ति, स्वेषु क्षेत्रेषु निपुणतया कार्यं कुर्वन्ति। एतत् मम कृते अत्यन्तमेव गौरवास्पदं वर्तते। ते इदानीमपि मां स्मरन्ति, मम संवादः तेभ्यः वर्तते इत्यपि महान् परितोषस्य विषयः मम वर्तते। प्रायशः अस्माकं संस्कृतपण्डिताः कथयन्ति यत् संस्कृतं रसति, शास्त्राणि क्षयं यान्ति, शास्त्राणां रक्षितारो न सन्ति। मम अनुभवः भिन्नः वर्तते। अहं यत्र यत्र गच्छामि तत्र तादृशाः युवानः दृश्यन्ते ये शास्त्रेषु येषाम् असाधारणी गतिर्भवति, स्वेषु संस्कृतक्षेत्रेषु ते प्रगल्भन्ते इति एतादृशः युवानः मया अवलोक्यन्ते। अत एव मम तु महान् परितोषः वर्तते। संस्कृतं नैव रसति, संस्कृतशास्त्राणि क्षयं नैव यान्ति, यतोहि अस्माकं या शिष्यपरम्परा वर्तते सा प्रवहमाणा वर्तते, सा विकासं यान्ति वर्तते। अस्माकं यत्किमपि अस्माभिर्ज्ञायते तत्सर्वं ते उज्ज्वलतरं विदधति इति मम वस्तुतः अनुभवः वर्तते। सर्वेभ्यः शिष्येभ्यः अहं परितुष्यामि, प्रसीदामि, एवमेव तेषाम् अध्ययनं तेजस्वी भवतु। तेषामपि शिष्यानुशिष्याः, तेषामपि ये अनुशिष्याः सन्ति, अस्माकं या शिष्यपरम्परा वर्तते सा सन्तत्या वर्धते, जनरेशन् टु जनरेशन् वृद्धिं याति इत्यपि मत्कृते सन्तोषस्य विषयः वर्तते। इदानीं विद्यावंशविषये भवद्भिः उक्तः, तत्र प्रसङ्गवशात् एकः प्रश्नः इदानीं मनसि आयाति। भवद्भिः उक्तं यद् रेवाप्रसाद द्विवेदी महोदयाः सप्ताहाभ्यन्तरे रसगङ्गाधरस्य प्रथमम् आननं पाठितवन्तः इति। अद्यत्वे विश्वविद्यालयस्य पाठ्यक्रमेषु सम्पूर्णवर्षस्य पाठ्यक्रमे एकम् आननं पाठ्यते। तर्हि किं तदानीन्तन पाठ्यपद्धतिः भिन्ना आसीत् अथवा इदानीं कश्चन ग्रहणे कश्चन ह्रासः अस्ति? तेन भवद्भिः उक्तम् इदानीं विकासः अस्ति, किन्तु अस्माभिः एवमपि श्रूयते यत् पूर्वतनकालेषु सप्ताहाभ्यन्तरे आचार्याः काव्यप्रकाशं पाठयन्ति स्म। अद्यत्वे तु यदि सप्ताहाभ्यन्तरे काव्यप्रकाशः अथवा रसगङ्गाधरसदृशः ग्रन्थः पाठ्यते, एकस्य परिष्कारस्य बोधने एव सप्ताहः गच्छति। इदानीं किमत्र विकासः वा ह्रासः वा इति अस्माकं मनसि प्रश्नः जायते। अयं जटिलः प्रश्नः वर्तते। विकासोऽपि वर्तते, सममेव किञ्चित् ह्रासोऽपि वर्तते इति युगपत् प्रक्रिया वर्तते। वस्तुतः ज्ञानधाराणां विकासः भवति, अन्ये नानाविषयाः इदानीम् उद्गताः सन्ति। शिक्षापद्धतौ विषयाणां नैकेषां विषयाणां समावेशः सञ्जातः। अत एव इदानीं किञ्चित् अवान्तरविषयेषु छात्राणां प्रसारः अधिकतरः सञ्जायते, तेषाम् एकाग्रता तादृशी नास्ति। अस्माकं गुरोपि यथा साभिनिवेशं तदानीन्तने काले अध्यापयन्ति स्म, तथा तेषाम् इदानीम् अध्यापनशैली तादृशी न वर्तते इति वक्तुं शक्यते। यतोहि एकाग्रता तस्य कृते अपेक्षते। एकाग्रतया ग्रन्थविमोचनं करणीयं, येन यदि सर्वेषां तत्र एकाग्रता यदि भवति तर्हि त्वरितं ग्रन्थस्य बोधः भवति इति तदानीं भवति स्म। इदानीं तत्र विच्छिन्नता किञ्चित् प्रकीर्णत्वात् उच्छेदः भवति इत्यपि प्रकीर्णता वर्तते, प्रसारः वर्तते। तो नानाविद्याः इदानीं सन्ति, आधुनिकाः विषयाः बहवः सन्ति, तेपि अध्येतव्याः भवन्ति छात्राणां कृते। छात्राणां कृते किञ्चित् डिस्ट्राक्षन् भवति, तत्र नानाकार्येषु तेषां मतिः व्याप्रियते। अतः गुरूणां कृतेपि छात्राणां कृतेपि एतादृशः प्रकीर्णत्वात् किञ्चित् मूलपरम्परया विच्छेदः भवति इति अस्माभिः इदानीन्तने काले यादृशी शिक्षापद्धतिः अस्माकं शिक्षासंस्थासु विशिष्य संस्कृतविश्वविद्यालयेषु वर्तते, तत्र इयं समस्या वर्तते। अत्र विकासोऽपि वर्तते, यतोहि यानि शास्त्राणि यथा प्राचीनकाले अध्याप्यन्ते स्म, केवलं तान्येव शास्त्राणि तथैव यदि अध्याप्यन्ते तर्हि विकासो न भवति। तत्र केवलं शास्त्रावबोधः यथावत् भवति। यथावत् यदि विद्या अस्माभिः अधिगम्यते तर्हि विकासः कथं भवेत्? तो विद्यायाः विकासोऽपि भवेत्। तर्हि नाना ये अवान्तरविषयाः आधुनिकाः विषयाः सन्ति,
तस्याः सङ्गतिः अस्माकं विद्यायाः विधाय तस्याः विकासः करणीयः इति कश्चन समावयः, कश्चन चेलेञ्ज् अस्माकं पुरतः वर्तते। तस्य समावयस्य सामुख्यम् अस्माकं ये युवानः सन्ति ते कथं कुर्वन्ति इति तेषां कार्यं वर्तते। तो तेषु अवश्यं केचन ये मेधाविनः सन्ति, येषाम् अध्ययनं तेजस्वी वर्तते, ते अवश्यं तस्य तादृशं समाधानं करिष्यन्ति इति अहं विश्वसिमि। तो अयं यः समावयः वर्तते, एतत् करणीयं वर्तते अस्माकं, यत् ज्ञानस्य प्रसारः सञ्जातः, वैश्विकः प्रसारः सञ्जातः। तो इदं यत् ग्लोबलैजेशन् भवति, तत्र भूमण्डलीकरणं भवति शिक्षाव्यवस्थायां, विदेशेभ्योऽपि नानाविषयाः आगच्छन्ति, नवीना शिक्षापद्धतयः आगच्छन्ति, तेषां सङ्गतिः अस्माभिः आपादनीया। तत् प्राचीनमपि रक्षणीयम्, अर्वाक्तनमपि अस्माभिः सम्मुखीकरणीयम् इति कश्चन अस्माकं कृते कार्यं वर्तते, ध्येयं वर्तते, समावयोऽपि वर्तते। तस्य सामुख्यम् अस्माभिः विधातव्यम् इत्येव अहं वक्तुं शक्नोमि। तेन सर्वथा अस्माभिः निराशैः नैव भाव्यं, यतोहि सम्भावना तत्र जागर्ति। यथा यथा प्रसारः भवति अस्माकं मेधा अपि उज्ज्वलतरा जायते। एवं च तत्र साधनानि इदानीं समधिकतरं विकसितानि सन्ति। अस्माकं काले यावन्ति साधनानि आसन्, तेभ्यो अधिकतरं साधनानि इदानीं यान्त्रिकसाधनानि बहूनि सन्ति। अस्माकं कृते सङ्गणक विधा वर्तते, ततः अस्माभिः ज्ञानस्य संरक्षणम् अधिकतरं चारुतया विधातुं शक्यते। तो अस्माकं कृते सुविधा अपि सौविध्यमपि इदानीं वृद्धिं गतं। तस्य अस्माभिः लाभः ग्राह्यः। प्राचीनमपि रक्षणीयं, शास्त्रपरम्परापि रक्षणीया। अर्वाक्तने काले यः विकासः सञ्जातः सोऽपि अस्माभिः स्वागतीकरणीयः इत्येव वक्तुं शक्यते। इदानीम् आचार्याः अन्यः प्रश्नः उदितः। इदानीं यथा यथा अध्ययने सौविध्यं प्राप्यते, इदानीं नूतनशिक्षानीतिः आगता, तदनन्तरं मल्टिडिसिप्लिनरी अध्ययनं कर्तव्यम् इति इदानीं तस्याः शिक्षानीतेः क्रियान्वयनमपि जायमानम् अस्ति। इदानीम् आधुनिकतन्त्रांशानाम् अध्ययने अध्यापने च उपयोगः अस्ति। तदा सौविध्यकल्पनाय एव अस्ति छात्राणां। किन्तु एवमपि केषाञ्चन शिक्षकाणाम् अनुभवः, यदा छात्रेभ्यः रेकार्डिङ्ग् सौविध्यम् अस्ति चेत् ते कक्षायां तथा एकाग्रमनसा न शृण्वन्ति। ते तथा चिन्तयन्ति इदानीं रेकार्ड् कुर्मः, अनन्तरं वयं श्रोतुं शक्नुमः, अथवा एतद् अन्यत्रापि प्राप्यते इति तेषां मनसि कदाचित् भावः आगच्छति। तर्हि किम् अस्माभिः एतेषां तन्त्रांशानां कथम् उपयोगः करणीयः, येन विद्यास्थानानां प्रसारः भवतु, येन विद्या सुदृढा भवतु इति अन्यः। अथवा किम् एतत् सौविध्यं किं कष्टाय तु न कल्प्येत अग्रे? अयमपि जटिलः प्रश्नः वर्तते, किन्तु यथा अहं स्वानुभवेन जानामि, तो यत् तान्त्रिकी या सुविधा वर्तते, यत् सौविध्यम् अस्माभिः सहजं प्राप्तं, स तु अपाकर्तुं नैव शक्यते। अहं स्वयमेव सङ्गणकयन्त्रस्य बहुशः उपयोगं करोमि। तेन बहु मया लिखितं, प्रकाशने सौविध्यं सञ्जातं, मम ये ग्रन्थाः सन्ति तेषां संरक्षणे, त्वरितं लेखने तेन सौविध्यं सञ्जातं। तो स तु इदानीम् अनिवार्यः सञ्जातः, एतद् उपकरणम् अनिवार्यं सञ्जातं, त्याज्यं नैव भवति, त्यक्तुं नैव शक्यते। किन्तु अस्माकं या मेधा वर्तते, यत् कण्ठस्थीकरणपद्धतिर्या आसीत्, सापि रक्षणीया। मया प्रथमकक्षायाम् अमरकोशस्य प्रथमं काण्डं कण्ठाग्रीकृतं। तो यावदिदानीं स्मर्यते तद् अत्यन्तमेव उपकारकं भवति। अमरा निर्जरा देवा तीदृशा विबुधासुरा इत्येतदारभ्य अमरकोशः यावान् अधीतः कण्ठाग्रीकृतः, स मत्कृते इदानीमपि उपकारकं भवति। अत एव संस्कृतं रटनभाषा वर्तते इति कृत्वा एतां ये संस्कृतस्य प्रतिपादयन्ति ते वस्तुतः अत्यन्तमेव दयनीयाः सन्ति। यतोहि यावत् रटनं विहितं तद् अत्यन्तमेव उपकारकम् अस्माकं सञ्जातं, तेन मेधा अस्माकं वृद्धिं गता। यतोहि यावन्तः अंशाः अमरकोशस्य स्मर्यन्ते ते अस्माकं मेधां स्फूर्तयन्ति इति मम अनुभवः वर्तते। अत एव उभयमपि अस्माभिः संरक्षणीयम्। अस्माकं या शास्त्रानुशीलनपद्धतिः यत्र पङ्क्तिः स्मर्यते, ग्रन्थे विमोचनं यत्र क्रियते, पङ्क्तिपाठः विधीयते,
सापि अस्माभिः रक्षणीया, किन्तु या तान्त्रिकी पद्धतिर्वर्तते सा इदानीम् उपादेया वर्तते, सापि अस्माभिः स्वीकर्तव्या। उभयोः समन्वयः अस्माभिः करणीयः। एतद् असम्भवं न वर्तते, यतोहि केचित् बहवः विद्वांसः तादृशाः सन्ति येषाम् आचरणं येषां जीवनं विलोक्य अहम् एतद् विश्वसिमि यद् समन्वयः उभयोः कर्तुं शक्यते। आचार्यवर्याणां रेवाप्रसादद्विवेदिनां यद्यद् मया अवलोकितं जीवनं तेनापि मम विश्वासः अयं दृढीयान् जायते। ते अत्यन्तमेव अग्रगामिनः पण्डिताः आसन्। मया दृष्टं यत् तेषां सविधे यदा टङ्कणयन्त्रस्य उपयोगः अस्माकं संस्थासु तथा न भवति स्म, मेनुवल् टैप्रैटर्, तदा JK टैप्रैटर् इति अत्यन्तमेव लघु टङ्कणयन्त्रम् आगच्छति स्म। हिन्दीभाषायाः कीबोर्ड् सहितं तेषां सविधे तत् टङ्कणयन्त्रम् आसीत्। तेन ते सीताचरितं महाकाव्यं तैः समग्रं टङ्कयित्वा अस्माकं गुरुपादेभ्यः उपाध्यायवर्येभ्यः तैः अर्पितं, तैः प्रकाशितं। कथं ते टङ्कणं कुर्वन्ति स्म इति मया अवलोकितम्। अत्यन्तमेव प्राचीनं तद् उपकरणं वर्तते। इदानीं तु सौकर्यम् अधिकतरं जातं। वृद्धावस्थायामपि ते सङ्गणकयन्त्रस्यापि ते उपयोगं कुर्वन्ति स्म। एतादृशाः परमगुरवः अस्माकं ये सन्ति, मेधाविनः पण्डिताः सन्ति, श्रेष्ठाः पण्डिताः सन्ति, विंशशतकस्य सर्वोत्तमपण्डितेषु तेषां मूर्धन्यपण्डितेषु ते गणनार्हाः सन्ति। तेपि तथा वस्तुतः संस्कृतपाण्डित्यं, संस्कृतस्य या परम्परा वर्तते सा परम्परां च आधुनिकतां च युगपत् आलिङ्गते इत्येव अयमेव उपायः वर्तते यत् उभयोः अस्माभिः, यतोहि केवलम् एकस्य ग्रहणे सर्वनाशः कदाचित् स्यात्, यतोहि तस्यापि रक्षा सम्यक् न स्यात्, यतोहि तस्य तत्र क्षयः स्यात्। यदि यथावत् केवलं शास्त्रं रक्ष्यते तर्हि तत्र तथा उपादेयता न स्यात्, तेन तस्यैव क्षयः स्यात्। तेजस्वी ज्ञानं कदा भवति यद् नवीनं चिन्तनं भवति, नवीना या प्रगतिर्भवति, नवीना या उन्नतिर्भवति, तेनापि तस्य सामञ्जस्यम् अस्माभिः विधेयम्। अस्माकं या आचार्यपरम्परा वर्तते तस्यां परम्परायां सर्वथा इयं प्रवृत्तिर्वर्तते यद्यद् नवीनं चिन्तनं जायते, नवीना विकासः जायते, तेनापि सङ्गतिं ते आपादयन्ति प्राचीनशास्त्रपरम्परायाः। अयमेव उपायः इदानीं वर्तते। असम्भवं नास्ति यत् या किमपि उन्नतिः सञ्जायते, तान्त्रिकी समुन्नतिः सञ्जायते, तान्त्रिकसाधनानि इदानीं समधिकतरं सन्ति, तेषामपि उपयोगः अस्माभिः क्रियेत, किन्तु केवलम् एकस्यैव उपयोगः क्रियेत इति तु उचितं न स्यात्। तेन तु नाशः स्यात्, अस्माकं क्षतिः स्यात् इति अहं मन्ये। तो केचन अस्माकं छात्राः यदि कथयन्ति यत् अस्माकं मोबैल् मध्ये सर्वं वर्तते, किमर्थं स्मरणीयम् इति यदि ते आग्रहं कुर्वन्ति तर्हि तत्तु शोभनं नास्ति। मोबैल् मध्ये अवलोकयन्तु, पञ्जिकाः अवलोकयन्तु, ब्रौसिङ्ग् कुर्वन्तु, किन्तु स्वकीये मस्तिष्के अपि स्थापयन्तु, ते मेधामपि स्वकीयां वर्धयन्तु इत्येव ते अस्माभिः कथनीयाः। अस्तु आचार्य, इदानीं वैयक्तिकजीवनसन्दर्भे एकः इतोपि प्रश्नः। पाठनं लेखनम् इति तु भवतां जीवनम् इति वयं जानीमः, किन्तु एतद् अतिरिच्य केषु कार्येषु, केषु विषयेषु भवतां रुचिः आसीत् इति, किम् अन्यत् एताभ्याम् अन्यत् किं भवन्तः कुर्वन्ति स्म इति, विशेषतः युवजीवने यथा चित्रपटदर्शनम् अथवा अन्यकार्येषु, क्रीडासु कथं भवतां प्रवृत्तिः आसीत् इति। नानाक्षेत्रेषु मम प्रवृत्तिः आसीत्। छात्रकाले एव चित्रपटानि बहु रोचन्ते स्म, प्रायः गच्छामि स्म। मम पितृपादाः अपि सपरिवारम् अस्मान् नयन्ति स्म। यदि शोभनं चलचित्रं यदि आगच्छति तदानीं तु येषु नगरेषु अस्माभिः उषितं तेषु नगरेषु एकमेव छविगृहं प्रायः भवति, अथवा छविगृहद्वयं कदाचित् भवति। छतर्पुरनगरे अहं स्मरामि, गोवर्धन टाकेज् इति एकमेव छविगृहम् आसीत्, अस्माकं गृहात् समीपमेव आसीत्। तो अहं छात्रवृत्तिराशिः मम समीपं वर्तते, अहं पितृपादान् कथयामि यत् अमुकं चलचित्रम् आगतम्, अहं द्रष्टुं गच्छामि इति कथयित्वा अहं द्रष्टुं गच्छामि स्म। तदानीं मुगले आज़म् इति चित्रम् अवलोकितं, मदर् इण्डिया इति चलचित्रम् अवलोकितम्। एतानि अत्यन्तमेव भव्यानि चलचित्राणि आसन्, यानि अत्यन्तमेव उदात्तानि भव्यानि चलचित्राणि तानि मया सस्पृहम् अवलोकितानि। यानि अत्यन्तमेव हीनानि चलचित्राणि तानि प्रायशः मया त्यक्तानि इति तादृशी प्रवृत्तिः। यत्र महान्तः कलाकाराः अभवन्
तानि चलचित्राणि अहम् अवलोकयामि स्म। इदानीमपि चलचित्रेषु मम रुचिर्वर्तते, किन्तु गत्वा नैव पश्यामि। छविगृहेषु प्रायशः न गच्छामि। क्वचित् स्वतः यदि दूरदर्शनमध्ये शोभनं चलचित्रम् आगच्छति तर्हि क्वचित् अवलोकयामि, तथा समयः इदानीं नास्ति। किन्तु ततोप्यधिकं सङ्गीते मम प्रवृत्तिः आसीत्। मम पितृपादानामपि सङ्गीते अत्यधिकं रुचिः आसीत्। ते भजनानि गायन्ति स्म। ते रामचरितमानसे अत्यन्तमेव तेषां गतिः आसीत्। ते प्रवचनकाराः आसन्। सामान्यजनानां कृते ते गीताम् अधिकृत्य, रामचरितमानसम् अधिकृत्य प्रवचनानि कुर्वन्ति स्म। सङ्गीतसहितं ते प्रवचनानि कुर्वन्ति स्म। तो सङ्गीतस्य क्षेत्रे मम या रुचिर्वर्तते सा तेषामेव संस्कारेण आगता। तथा अन्येषु केषुचित् क्षेत्रेषु, कलाक्षेत्रेषु अपि मम रुचिः, विशिष्य नाटके, रङ्गमञ्चे च। मया छात्रावस्थायां विद्यालयेपि नाटकेषु भागः गृहीतः। महाविद्यालये यदा अहम् आसं, मम पितृपादाः महाविद्यालये नाटकानां निर्देशनं कुर्वन्ति स्म। तेषु अपि क्वचित् मह्यं ते अभिनयाय अवसरं प्रदत्तवन्तः। आबाल्यात् नाटकेषु मया भागः गृहीतः। इयमेव प्रवृत्तिः मम बीजं सञ्जाता नाट्यशास्त्रानुशीलने। मया अवलोकितं यद् नाट्यशास्त्रम् अस्माकं पाठ्यक्रमे क्वचित् निर्धारितं न वर्तते। नाट्यशास्त्रं विना कथं संस्कृतनाटकानाम् अध्ययनं परिपूर्णं स्यात् इति कृत्वा एम् ए कक्षाम् उत्तीर्य मया नाट्यशास्त्रस्य अध्ययनम् आरब्धं। तदानीं यावत् नाट्यशास्त्रस्य कुत्रापि BA कक्षासु, MA कक्षासु वा पाठ्यक्रमे निवेशोऽपि नास्ति। मया स्वतः एव नाट्यशास्त्रस्य अध्ययनम् आरब्धं। तेन प्रायशः विगतेभ्यः 50 वर्षेभ्यः नाट्यशास्त्रक्षेत्रे मम अध्ययनं सातत्येन प्रायशः प्रवर्तते इति। पितृपादानां यः संस्कारः वर्तते, रङ्गमञ्चस्य यः संस्कारः तैः मह्यं प्रदत्तः, तद् तत्र बीजं सञ्जातं। तो नाटके, रङ्गमञ्चे च रुचिर्वर्तते। कलासु किञ्चित् रुचिर्वर्तते। चित्रकलायामपि यानि शोभनानि महतां चित्रकाराणां चित्राणि तानि अवलोकितुम् इच्छामि। केचन चित्रकाराः अत्यन्तं मह्यं रोचन्ते। सङ्गीते विशिष्य रुचिर्वर्तते इत्येव वक्तुं शक्यते। संस्कृतरङ्गमञ्चस्य इदानीन्तन या स्थितिः अस्ति, यथा वयं ज्येष्ठानां प्रवचनेषु शृण्मः, पूर्वम् ईदृशं भव्यं नाटकं भवति स्म। यद्यपि यदा भवन्तः कुलपतिरूपेण अस्माकं विश्वविद्यालये आसन् तदानीं रूपकमहोत्सवस्य आरम्भः जातः, किन्तु इदानीन्तन संस्कृतरङ्गमञ्चस्य या स्थितिः अस्ति देशे, किं सा सन्तोषास्पदा अस्ति वा इति? सन्तोषास्पदं तु तत्र नास्ति पूर्णतया, किन्तु महती सम्भावना तत्र जागर्ति इति अहं मन्ये। यतोहि संस्कृतरङ्गमञ्चस्य क्षेत्रम् इदानीम् अनावृतम् अस्ति। यदा वयं किशोराः आस्म, अस्माकं किशोरावस्थायां संस्कृतरङ्गमञ्चस्य क्षेत्रं तथा उन्मोचितं नासीत्। नाटकानि अभिनीयन्ते स्म, किन्तु यः पाश्चात्यरङ्गमञ्चः वर्तते, या शैली अस्माभिः अथवा यत् पार्सी रङ्गमञ्चः वर्तते, तस्य एव रङ्गमञ्चस्य शैलीमादाय अस्माभिः विद्यालये, महाविद्यालये नाट्यानि क्रियन्ते स्म। यतोहि नाट्यशास्त्रं नैव अधीतं केनापि। प्रायशः अस्माकं गुरुभिरपि अथवा अस्माभिरपि नाट्यशास्त्रं नावलोकितं। तत्र भारतीयरङ्गमञ्चस्य कीदृशी दिक् भवेत्, भारतीयरङ्गमञ्चस्य वैशिष्ट्यं किमपि वर्तते, तत्र शैली भिन्ना भवेत्, तत्र दिक्कालस्य स्वरूपं भिन्नं भवेत्, तत्र तादृशी यथार्थवादिनी शैली न भवेत् इति ये विचाराः संस्कृतरङ्गमञ्चस्य स्वरूपं यदा उन्मीलितं, तदा प्रायः 80-19-शततमे वर्षे विचारः एतादृशः प्रादुर्भूतः यत् संस्कृतरङ्गमञ्चस्य किञ्चित् विशिष्टं प्रस्थानं वर्तते। तदधिकृत्य विमर्शः आरब्धः, अनन्तरं च प्रयोगः आरब्धः। तेन काचन नवीनादिक् इदानीम् उन्मीलिता वर्तते यत् किमपि यादृशम् अभिनीयते आधुनिकरङ्गमञ्चक्षेत्रे तद् भवतु, तत् तिष्ठतु, किन्तु तत् समानान्तरम् अस्माभिः नाट्यशास्त्रसम्मतस्य रङ्गमञ्चस्य निर्माणं विधाय नाट्यशास्त्रसम्मताः प्रयोगाः इदानीं करणीयाः। तेन अस्माकं भारतीयरङ्गमञ्चस्य अभिज्ञानं भवेत्। यत् अस्माकम् इदं पारम्परिकं रङ्गमञ्चं
पारम्परिकः रङ्गमञ्चः अस्माकम् एतादृशः वर्तते, तस्य प्रतिष्ठा इदानीम् अस्माभिः करणीया। एतद् अस्माकं कृते साधनीयम् इदानीं वर्तते। इयं दिक् इदानीम् उन्मीलिता वर्तते, अस्यां दिशि अस्माभिः प्रवर्तनीयम्। यत् संस्कृतरङ्गमञ्चस्य दुदात्तं भव्यं पारम्परिकं स्वरूपं वर्तते, तस्य एकः अंशः केरल प्रदेशे या पारम्परिकशैल्या वर्तते, नाट्यविधाः वर्तन्ते, कूडियाट्टं, तेरुकुट्टु इत्याद्याः, तासु विधासु तस्य किञ्चित् अंशभूतं स्वरूपम् उन्मीलति। किन्तु नाट्यशास्त्रस्य अध्ययनानन्तरं यत् भव्यम् उदात्तं समग्रं स्वरूपं भारतीयरङ्गमञ्चस्य उन्मीलितं भवति, सः आविष्क्रियेत अस्माभिः इति सम्भावना इदानीं जागर्ति। इमाम् अहं महतीम् उपलब्धिं मन्यते। सा सम्भावना साकारतां तु नैव इदानीं यावत् गता। क्वचित् कावलं नारायण पणिक्कर महोदयानां प्रयोगेषु, अन्येषां वा प्रयोगेषु, अस्माकं राष्ट्रीयसंस्कृतसंस्थानस्य केन्द्रीयसंस्कृतविश्वविद्यालयस्य परिसरेषु अपि अस्माकं मेधाविनः योग्याः रङ्गमञ्चक्षेत्रे प्रशिक्षिताः छात्राः यदा प्रयोगं कुर्वन्ति, तदा सा सम्भावना किञ्चित् स्फुरति, किन्तु समग्रेण तस्याः सम्भावनायाः सम्पूर्णतया आविष्कारः इदानीं भवितुम् अर्हति इति महती सम्भावना इदानीं जागर्ति। तेन अहं तुष्यामि। वस्तुतः तत्र अस्माकं रङ्गमञ्चस्य क्षेत्रे किञ्चित् विकासः एव सञ्जातः इदानीन्तने काले, एतदेव अहं वक्तुं शक्नोमि। इदानीं भवतां काचित् तादृशी यात्रा, यस्याः विषये इदानीं स्मरणम् अस्ति, स्वदेशे वा विदेशेषु वा, रङ्गमञ्चम् अधिकृत्य अथवा अन्यविधं किमपि प्रयोजनं स्वीकृत्य काचित् यात्रा या स्मर्यते? मया यात्रा भवत्या कृता। एतावत्यो यात्रा मया कृता यत् कुत्र कदा अहं गतवान् इति इदानीम् अहं न स्मरामि। मया संस्मरणान्यपि तथा न लिखितानि। एतादृशं जीवनम् अभवत् यत् यदा अहं राष्ट्रीयसंस्कृतसंस्थाने कुलपतिरभवं तदा प्रतिसप्ताहं दिवसचतुष्टयं वा अन्यत्र गच्छामि। तेन बहु अटितं मया, सर्वं न स्मरामि। प्रथमा या विदेशयात्रा वर्तते सा सर्वथा स्मरणीया मत्कृते वर्तते, यतोहि प्रायशः 85-19 वर्षे अहं जर्मनी देशं गतवान्। UGC द्वारेण अहं प्रेषितः मासत्रयाय वा। तदा मया विमानद्वारेण बर्लिन् नगरम् अहं गतवान्। तो प्रथमं विमानम् आरुह्य मया धरित्री अवलोकिता। धरित्र्याः दर्शनं विमानेन यत् कृतं तद् अत्यन्तमेव रोमाञ्चकरं मत्कृते अभवत्। तु धरित्री दर्शनलहरी मया लिखिता, तस्याः श्लोका मन्दाक्रान्ता छन्दांसि इदानीं मनसि विमाने उपविष्टस्य मम मनसि स्फुरितानि, परस्ताच्च तानि छन्दांसि मया पूरितानि। तेन धरित्री लहरी मया जर्मनी देशे स्थित्वैव पूरिता इति सा यात्रा अत्यन्तमेव अविस्मरणीया वर्तते। जर्मनी देशस्य रङ्गमञ्चः अवलोकितः। ब्रेख्त महोदयस्य बर्लिन् एन्सेम्बल् इति या संस्था वर्तते, सा संस्था कथं नाट्यानि करोति इति तत्र गत्वा अवलोकितम्। एतदपि अत्यन्तमेव मत्कृते समृद्धिकरः, अयमपि मत्कृते अत्यन्तमेव समृद्धिकरः अनुभवः वर्तते इति तस्याः यात्रायाः विषये अहं वक्तुं शक्नोमि। अन्याः भव्याः यात्राः सन्ति। अमेरिकादेशस्य, इङ्ग्लेण्ड् देशस्य, यूरोप् देशे हालेण्ड् देशस्य वा, वियेना नगरस्य वा यात्रा अत्यन्तमेव सुन्दराणि भव्यानि दृश्यानि विलोकितानि। निसर्गस्य प्रतिक्षणं परिवर्तनशीलं रूपं तत्र अवलोकितं। नाना सरिता विलोकिता, नाना आल्स् पर्वतः विलोकितः, हिमाच्छन्न आल्स् पर्वतः। तत्र वियेना नगरात् अहं यदा गतवान् अन्यं नगरं, तदा आल्स् पर्वत हिमालयवत् अत्यन्तमेव उत्तुङ्गः पर्वतः वर्तते। यद् नगरं वर्तते तत्रापि अनवरतं सङ्गीतं, नाट्यं, नर्तनं च प्रचलति। अत्यन्तमेव रमणीयं तादृशं नगरं तत्र वर्तते। तद् दर्शं मया आल्स् पर्वते मेघदूतम् इति संस्कृते कविता लिखिता। तो यथा यात्रा कृता तथा मम रचनाशीलता अपि वृद्धिं गता। अटनं यथा कृतं तथा अनुभवाः लब्धाः। ते अनुभवाः मम साहित्यरचनायामपि परिपक्वतां याता इति। नाना यात्रा मया विहिता। सर्वासां यात्राणां
यथावत् स्मृतयो न भवन्ति न सन्ति किन्तु यात्रा उपकारकाः अभवन् मत्कृते इति वक्तुम् अहं शक्नोमि। यस्तु सञ्चरते देशान् इति सुभाषितम् अस्ति। धरित्रीदर्शनलहर्याः उल्लेखः भवद्भिः कृतः। तत्र मध्ये मध्ये मेघदूतस्य अपि पङ्क्तयः सन्ति। अपि च अहं तु साहित्यस्य तथा प्रवीणः छात्रः नास्मि, किन्तु स्मरामि शैम्पेन् अथवा एतादृशवस्तूनां तत्र प्रथमतया उल्लेखः अस्ति धरित्रीदर्शनलहर्यां। यथा ते शैम्पेन् उद्घाटयन्ति तस्य एकं सुन्दरं चित्रं तत्र अस्ति। किम् एतादृश नूतनप्रयोगैः अन्यैः कविभिः आक्षेपाः न कृताः वा समालोचकैः? भवद्भिः बहवः नूतनाः प्रयोगाः काव्येषु कृताः। पारम्परिकी एका धारा आसीत्, एका इदानीं विनूतना काचित् धारा भवद्भिः आरब्धा। संस्कृते ये साहित्यं रचयन्ति तेषां कृते इयं समस्या भवति। यदि ते नवीनान् प्रयोगान् कुर्वन्ति तर्हि पारम्परिकाः पण्डिताः तान् आक्षिपन्ति। क्वचित् स्खलनानि जायन्ते। नवीना शब्दावली अस्माभिः उपादीयते। आङ्ग्लभाषायाः शब्दाः आगच्छन्ति। संस्कृते शैम्पेन् कृते किं कथ्येत? मध्या इति तु वक्तुं न शक्यते। शैम्पेन् तु शैम्पेन् एव भवति। तत्र तु विशिष्टं नाम वर्तते। विशिष्टस्य पदार्थस्य कृते विशिष्टं नाम वर्तते। सामान्या मदिरा नास्ति, विशिष्टा वर्तते। अतएव शैम्पेन् इत्येव लिखितं। मदिराविशेषः वर्तते। तो मृद्विका वा अन्यानि नामानि तथा न सङ्गच्छन्ति, यतोहि तस्याः निर्माणप्रणाली भिन्ना भवति इति कृत्वा इयं तु अस्माकं कृते एतत् तु अनिवार्यं भवति यत् वस्तुविशेषं वर्तते आधुनिकं, तस्य कृते सम्यक् बोधाय यत् विशिष्टं नाम वर्तते या विशिष्टा संज्ञा वर्तते सा एव प्रयोज्या। किन्तु धरित्रीदर्शनलहर्यां यथा मया पूर्वमपि उक्तं यत् कालिदासस्य स्मृतयः सन्ति, भवद्भिरपि उक्तं, तो कालिदासः मुहुर्मुहुः आगच्छति तत्र, और आधुनिकं यद् वर्तते तदपि तत्र मुहुर्मुहुः सम्मुखं वर्तते। तो अयं यः रचनाकारः वर्तते सः कालिदासस्य कथं संगति आपाद्य अथवा मुहुर्मुहुः कालिदासः उदयति, तो तम् अपाकृत्य कथं नवीनं रचयामि इत्यपि असौ कवि कथयति। यतोहि वयं परम्परायां तथा निरताः स्मः। परम्परायाम् अस्माकं मनः तथा रमते यद् क्वचित् सर्वथा पारम्परिकी एव रचना अस्माभिः क्रियते। यदि सर्वथा पारम्परिकी एव रचना यथा पूर्वं क्रियते स्म तथैव यदि कुर्मः तर्हि अस्माकं नावीन्यं किं स्यात् इति समस्या तत्र तस्मिन् काव्ये उत्थापिता वर्तते। यत् कालिदासस्य अनुकरणं कृत्वैव यदि अहं लिखामि, मेघदूत सदृशमेव किमपि लिखामि, तर्हि मम किं स्यात् तत्र? तो अयं कालिदासः कथम् अपाकरणीय इत्यपि क्वचित् तत्र भावः प्रकटीकृतः वर्तते। यद्यत् किमपि वस्तु वर्णयामि तत्रैव कालिदासस्य मेघदूतपदावली आगच्छति। कालिदासः स्मृते मया, एतत् कथं भवति, एनं कविम् अपाकृत्य स्वकीयं किमपि साधयामि इत्यपि असौ कविः तत्र अभिप्रैति। इयं रचनाशीलतायाः समस्या वर्तते। परम्परा यदि सर्वथा अस्माकं मनसि तथा संश्लिष्टा वर्तते तर्हि सा क्वचित् सीमानं रचयति, क्वचित् बन्धनं सा भवति। तो तत् बन्धनं त्रोटयित्वा कथं सर्वथा नवीनम् अस्माभिः आविष्करणीयम् उद्भावना अस्माकं भवेत् इति समस्या रचनाशीलतायाः वर्तते। सा समस्यापि तत्र तस्मिन् काव्ये मया किञ्चित् तस्याः समस्याः निराकरणाय मया सर्वथा अस्पृष्टाः बिम्बाः क्वचित् तत्र चित्रीकृता। या धरित्री वर्तते सा अत्यन्तमेव दरिद्रा महिला इव प्रतीयते। हिमाच्छन्नं तत्र स्फुटितं तस्याः वस्त्रं वर्तते। एतादृशी सा महिला विमानात् सा प्रतीयते इति किञ्चित् एतादृश्या नवीना परिकल्पना तत्र कृता, या आधुनिकं भावबोधं तत्र उद्भावयन्ति इति अहं मन्ये। इति तत्र धरित्रीदर्शनलहर्यां प्रथमयात्रायां यत् काव्यं लिखितं तत्र रचना प्रक्रिया कीदृशी वर्तते इत्यपि अस्माभिः तस्य काव्यस्य परिशीलनेन ज्ञातुं शक्यते अथवा मया वक्तुं शक्यते। भवद्भिः विद्यावंशविषये वर्णनं कृतं शिष्याणां। स्वकुले अपि परिवारजनानां विशेषतः अस्माकं या गुरुमाता अस्ति तस्याः विषये, पुनश्च चिन्मयी भगिनी अस्ति, एतेषां परिवारजनानां विषये किमपि श्रोतुम् इच्छामः वयं। परिवारजनानां विषये तदेव अहं वक्तुमीहे
यदत्यन्तमेव सौभाग्यशाली अहमस्मि। यतोहि गार्हस्थ्यजीवने मया यावान् आनन्दः प्राप्तः, यावत् सुखं प्राप्तं, तद् सर्वेषां कृते सर्वत्र सुलभं न भवति। मम सहधर्मिणी सत्यवती या वर्तते, प्रायशः 50 वर्षेभ्यः मम जीवने सा यात्रा तस्याः वर्तते, सहयोगः वर्तते, अर्धाङ्गिनी वर्तते। सर्वेषु कार्येषु सममेव मया साकं स्कन्धेन स्कन्धं मेलयित्वा इयं तिष्ठति। मम यत् साहित्यिकं जीवनं वर्तते वा भविष्यति वा तत्र, अथवा यद् प्रशासनिकं जीवनं मम वर्तते, अध्यापकीयं जीवनं वर्तते, तत्सर्वं तथा सम्भाव्यमेव नासीत् यदि तस्याः सहयोगः न भवेत्। यतोहि प्रायशः एतद् भवति अस्माकं भारतीयपरिवारेषु यत् गृहिण्या बहु सहनीयं भवति। पत्युः उपकाराय पत्युः सर्वाणि दायित्वानि अविज्ञातं गृहिणी स्वीकुरुते, सा बहु सहते इति प्रायशः भवति। तो एतत् सर्वम् अस्माकं भारतीयनारीणां या संस्कारशीलता वर्तते, सहयोगभावना या वर्तते, तस्याः परिणामः वर्तते। अत्यन्तमेव संस्कारशीलात् परिवारात् सा आगच्छति। तस्याः पितृपादाः अपि अस्माकं श्वशुरवर्याः अत्यन्तमेव महात्मानः ते आसन्, आध्यात्मिकविभूतयः ते आसन्। तु तेषां संस्कारः तस्याः चरित्रे वर्तते। अत एव तस्याः बहु अवदानं मम जीवने वर्तते। मम 3 कन्याः सन्ति। सर्वाः कन्याः अत्यन्तमेव असाधारणाः सन्ति। असाधारण्या उपलब्धयः तासां सन्ति। ज्येष्ठाया कन्या वर्तते, सा लण्डन् नगरे इंग्लैण्ड् चिकित्सकपदे कार्यं करोति। इंग्लैण्ड् देशस्य श्रेष्ठेषु चिकित्सकेषु तस्याः गणना भवति। मम यः जामाता वर्तते, तस्याः पतिः यः वर्तते, सोऽपि चिकित्सकः वर्तते। मध्यमा या कन्या वर्तते, सा अभियन्त्रिपदे कार्यं करोति अमेरिकादेशे। तस्याः पतिः मम अपरः जामाता, सोऽपि अभियन्त्रिपदे कार्यं करोति। अत्यन्तमेव प्रशंसां प्राप्नुवन्तौ इमौ दम्पती अमेरिकादेशे। या मम कनिष्ठा कन्या वर्तते, तस्य सङ्गीते अनितरसाधारणी गतिर्वर्तते। भृशं प्रशंसां प्राप्तवती वर्तते, ख्यातिं गता वर्तते। नैपुणी तस्याः वर्तते। तस्याः पतिरपि मम यः कनिष्ठा जामाता वर्तते, सोऽपि सङ्गीतक्षेत्रे अत्यन्तमेव श्रेष्ठं कार्यं सम्पादयति। चलच्चित्रेषु अन्येषु क्षेत्रेषु सङ्गीतनिर्देशने उभयोः दम्पत्योः अतिमहद् अवदानं वर्तते इति मम महान् परितोषः वर्तते स्वकीये पारिवारिके जीवने। मम कदापि एतादृशी भावना न अभवत्। यदि कदाचित् क्वचित् पूर्वं कन्यानां यदा जन्म अभवत् तदानीं यदि आसीदपि, सा भावना इदानीं सर्वथा उन्मूलिता वर्तते। पुत्रः यदि नास्ति तर्हि मम का गतिर्भविष्यति, एतादृशेषु विचारेषु मम विश्वासः नास्ति। यदि पुत्रः नास्ति तर्हि मम नरके पतनं भविष्यति इति एतादृशः विचारः क्वचिदपि कदापि मम मनसि नास्ति। क्वचित् तु पुत्रेभ्योऽपि अधिकं सौभाग्यं भवति इदानीं कन्यकानां जन्म परिवारे। ताः कन्यकाः अस्माकं कृते अत्यन्तमेव ऐहिकीम् आमुष्मिकीं च सद्गतिं दास्यन्ति इति एतादृश्यः कन्याः सर्वत्र सर्वेषां भवन्तु इति मम शुभकामना वर्तते। एतदेव स्वकीयपारिवारिकजीवनस्य कृते अहं वक्तुं शक्नोमि। तत्र पूर्वग्रहपत्रिकायां सा एवं पत्रिका वर्तते। चिन्मयी भगिनी सुपरमैन् मम पिता इति यद् आलेखं लिखितवती, तत्र तया उक्तं यदा मम पितुः अनुशासनं बहु गृहे भवति स्म इति कारणतः यदा कदाचित् सः बहिः गच्छति स्म तदानीं वयम् आनन्दिताः भवामः स्म। इदानीं एतादृशे अनुशासने सत्यपि यः स्नेहः, कन्यापितृत्वं खलु भागधेयम् इति यदस्ति भवतां,
इदानीमपि याः विदेशं गताः सन्ति भगिन्यः, ताभिः सह निरन्तरं संवादः, इदानीं भारतस्य वैशिष्ट्यमपि तत्र अस्माभिः सह गच्छति इति। एवं भवति। यतोहि भारते महती रुचिर्वर्तते। मम ये नप्तारः सन्ति, त्रयः नप्तारः सन्ति, सर्वेषां भारते रुचिर्वर्तते। संस्कृतश्लोकाः स्मर्यन्ते, तैः स्तोत्राणि, ज्येष्ठाय नप्ता वर्तते, स्तोत्राणि गायति इति भारतीयसंस्कृतौ भारतीयपरम्परासु ते रुचिं गृह्णीयुः, अधिकतरं रुचिं गृह्णीयुः इति अहं मन्ये। विदेशे निवसन्तोपि ते भारतेन सम्बद्धाः भवन्ति। अयमपि वस्तुतः देशस्य कृते, राष्ट्रस्य कृते उपकारकमेव भवति। यद् बहिर्गत्वा ते यशः सम्पादयन्ति, भारतस्य नाम उज्ज्वलयन्ति, शोभनं कार्यं कृत्वा भारतस्य अवदानं तत्र विस्तारं गमयन्ति, अयं देशसेवायाः एव प्रकारः वर्तते। तेषां या सन्ततयः स्युः ताः अपि भारतीयं मूलं स्वकीयं रक्षयिष्यन्ति इति मम विश्वासः वर्तते।